ಪಂಚಮುಖಿ ಆಂಜನೇಯನ ಕೆಲವು ಮಂತ್ರಗಳು. ಓಂ ಹರಿಮರ್ಕಟ ಮರ್ಕಟಾಯ ಸ್ವಾಹ. ಓಂ ನಮೋ ಭಗವತೆ ಪಂಚವದನಾಯ ಪೂರ್ವಕಪಿಮುಖಾಯ ಸಕಲಶತ್ರುಸಂಹಾರಕಾಯ ಸ್ವಾಹ. ಓಂ ನಮೋ ಭಗವತೆ ಪಂಚವದನಾಯ ದಕ್ಷಿಣಮುಖಾಯ करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवाराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनोर्ध्वमुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा। हस्ताब्जैरसि सख्रेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहम्।